Om Jai Sri Mahagam Ganapataye Namaha. Om Namah Shivaya. Today we will try to hear the slokas from Lord Sri Siva Sahasra Parayanam from 56 till 60 and learn them. The text of these slokas are given in the description below. ఇవాళ మనము శ్రీ శివసహస్ర పారాయణంలోని 56 నుండి 60 శ్లోకముల వరకు విని నేర్చుకుందాము. ఈ శ్లోకముల యొక్క టెక్స్ట్ కింద డిస్క్రిప్షన్ భాగంలో ఇవ్వబడినది. మహామూర్ధా మహామాత్రో మహానేత్రో నిశాలయః మహాంతకో మహాకర్ణో మహోష్టశ్చ మహాహనుః మహానాసో మహాకంబుర్మహాగ్రీవः శ్మశానభాక్ महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानको महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः। ఓం నమః శివాయ.